श्रीमद्भागवत महापुराणं तृतीयस्कन्धः अथ विंशोऽध्यायः। 20வது அத்தியாயம். பிரம்மதேவரது பல்வகை படைப்புகள். शौनक उवाच महीं प्रतिष्ठाम् अद्यस्य सौते स्वायम्भुवो मनुः कान्यन्वतिष्ठद्वाराणि मार्गायावरजन्मनां क्षत्ता महाभागवतः कृष्णस्यैकान्तिकः सुहृत् यस्तत्याजाग्रजं कृष्णे सापत्यमघवानिधि द्वैपायनादनवरो महित्वे तस्य देहजः सर्वात्मनाश्रितः कृष्णं तत्परंश्चाप्यनुव्रतः किम् अन्वपृच्छत् मैत्रेयं विरजास्तीर्थसेवया उपगम्य कुशावर्थ आसीनं तत्त्ववित्तमं तयोः संवदतो सूत प्रवृत्ता ह्यमलाः कथाः आपो गङ्गा इवाग्निः हरे पादाम्बुजाश्रयाः तानः कीर्तय भद्रं ते कीर्तन्योदार्यकर्मणः रसज्ञः को नु तृप्येत हरिलीलामृतं पिबन् एवमुग्रश्रवाः पृष्ट ऋषिभिर्नैमिषायनैः भगवत्यर्पितात्यात्म स्थानाः श्रूयतामिति। सूत उवाच हरे धृतक्रोडधनो स्वमायया निशम्य गोरुद्धरणं रसातलात् लीलां हिरण्याक्षमवज्ञया हतं सञ्जातहर्षो मुनिमाह भारतः। विदुर उवाच प्रजापतिपतिसृष्ट्वा प्रजासर्गे प्रजापतीन् किमारभत मे ब्रह्मन् प्रब्रूह्य व्यक्तमार्गवेत् ये मरीच्यादयो विप्रा यस्तु स्वायम्भुवो मनुः ते वै ब्रह्मण आदेशात् कथम् एतद् अभावयन् सद्वितीया किमसृजन् स्वतन्त्रा उत कर्मसु आहो स्वित्संहताः सर्व इदं स्म समकल्पयन्। मैत्रेय उवाच दैवेन दुर्वितर्क्येन परेणानिमिषेण च जातक्षोभाद् भगवतो महानासीद्गुणत्रयात् रजप्रधानान् महतः त्रिलिङ्गो दैवचोदितात् जातः ससर्जभूतातिर्वियदादीनि पञ्चशः तानि शैकैकशः स्रष्टुम् असमर्थानि भौतिकं संहत्य दैवयोगेन हैममण्डमवासृजन् सो असयिष्ठाब्धिसलिले आण्डकोशो निरात्मकः साग्रं वैवर्षसाहस्रम् अन्ववात्सीतमीश्वरः तस्य नाभेरभूत्पद्मं सहस्रार्कोरुदीदिति सर्वजीवनिकायौको यत्र स्वयमभूत्स्वराट् सोऽनुविष्टो भगवता यस्येते सलिलाशये लोकसंस्थां यथा पूर्वं निर्ममे संस्थया स्वया ससर्ज चायया विद्यां पञ्चपर्वाणमग्रतः
तामिस्रमन्दतामिस्रं तमो मोहो महातमः विससर्जात्मनः कायं नाभिनन्दं स्तमोमयं जगृहुर्यक्षरक्षांसि रात्रिं शुद्रुत्समुद्भवां शुद्रुड्भ्याम् उपसृष्टास्ते तं जग्दुमभिदुत्रुवुः मा रक्षतैनं जक्षध्वम् इत्योचुः क्षुद्रदर्दिताः देवस्थानाः संविघ्नो मां जक्षत रक्षत अहो मे यक्ष रक्षांसि प्रजायूयं बभूवित देवताः प्रभया याया दिव्यन् प्रमुखतो सृजत् ते अहार्षुर्देवयन्तो विसृष्टां तां प्रभामहः देवो देवाञ्जगनतः सृजति स्माति लोलुपान् तयेनं लोलुपतया मैथुनायाभिपेदिरे ततो हसन् स भगवान् असुरैर्निरपत्रपैः अन्वीयमानस्तरसा क्रुद्धो भीतः परापतत् स उपव्रज्य वरदं प्रपन्नार्तिहरं हरिम् अनुग्रहाय भक्तानाम् अनुरूपात्मदर्शनं पाहि मां परमात्मंस्ते प्रेषणेनासृजं प्रजाः तायिमायभितुं पापा उपाक्रामन्ति मां प्रभो त्वमेकः किल लोकानां क्लिष्टानां क्लेशनाशनः त्वमेकः क्लेशदस्तेषाम् अनासन्नपदां तव सोऽवधार्यास्य कार्पण्यं विविग्धात्यात्मदर्शनः विमुञ्चात्मतनुं घोरामित्युक्तो विमुमोचः त्वां कणच्छरणाम्भोजां मदविह्वललोचनां काञ्चीकलापविलसत् दुकूलच्छन्नरोधसम् अन्योन्यश्लेषयोत्तुङ्ग निरन्तरपयोधरां सुनासां सुद्विजां स्निग्ध हासलीलावलोकनां गुहन्तीं व्रीडयात्मानं नीलालकवरोधिनीम् उपलभ्यासुराधर्म सर्वे सम्मुमुहुस्त्रियम् अहो रूपम् अहो धैर्यम् अहो अस्यानवं वयः मध्ये कामयमानानाम् अकामेव विसर्पति विदर्कयन्तो बहुधा तां सन्ध्यां प्रमदाकृतिम् अभिसम्भाव्य विश्रम्भात् पर्यपृच्छन् कुमेधसः कासिकस्यासि रम्भोरु को वार्थस्तेऽत्र भामिनी रूपद्रविणपन्येन दुर्भगान्नो विभादसे या वा काचित्त्वमभले तिष्ट्या सन्दर्शनं तव उत्सुनोषीक्षमानानां कन्दुकक्रीडया मनः नैकत्र जयति शालिनि पादपद्मं ग्नन्त्या मुहुः करतलेन पतत्पदङ्गं मद्यं विषीदति बृहत्स्तनभारभीतं शान्तेव दृष्टिरमला सुशिखासमूहः इति सायन्तनीं सन्ध्याम् असुराः प्रमदायतीं प्रलोभयन्तीं जगृहुर्मत्वा मूढधियस्त्रियं प्रहस्य भावगम्भीरं
जिग्रन्त्यात्मानमात्मना कान्त्या ससर्ज भगवान् गन्धर्वाप्सरसां गणान् विससर्ज तनुं तां वै ज्योत्स्नां कान्तिमतीं प्रियां तयेव चादतुः प्रीत्या विश्वासु पुरोगमाः सृष्ट्वा भूतपिशाचांश्च भगवान् आत्मतन्त्रिणा तिक्वाससो मुक्तकेशान् वीक्ष्य चामीलयदृशौ जगृहुस्तद्विसृष्टां तां जृम्भनाख्यां तनुं प्रभोः निद्रामिन्द्रियविक्लेदो यया भूतेषु दृश्यते येनोचिष्टान् दर्शयन्ति तमुन्मादं प्रचक्षते ऊर्जस्वन्तं मन्यमान आत्मानं भगवानजः साध्यान् गणान् पितृगणान् परोक्षेणासृजत् प्रभुः त आत्मसर्गं तं कायं पितरः प्रतिपेदिरे साध्येभ्यश्च पितृभ्यश्च कवयो यद्वितन्वते सिद्धान् विद्याधरांश्चैव तिरोदानेन सोऽसृजत् तेभ्यो ददात्तमात्मानम् अन्तर्धानाख्यमद्भुतम् स किन्नरान् किं पुरुषान् प्रत्यात्म्येनासृजत् प्रभुः मानयन्नात्मनात्मानम् आत्माभासं विलोकयन् ते तु तज्जगृहुरूपं त्यक्तं यत्परमेष्ठिना मिथुनीभूय गायन्तस्तमे ओषसि कर्मभिः तेहेन वै भोगवता शयानो बहुचिन्तया सर्केऽनुपचिते क्रोधात् उत्ससर्जः तद्वपुः एहीयन्तामुतः केशा अहयस्तेऽङ्गजज्ञिरे सर्पाः प्रसर्पतः क्रूरा नागा भोगोरुकन्दराः स आत्मानं मन्यमानः कृतकृत्यमिवात्मभूः तदा मनून् ससर्जान्ते मनसा लोकभावनान् तेभ्यः सोऽध्यसृजत् स्वीयं पुरं पुरुषमात्मवान् तान् दृष्ट्वा ये पुरा सृष्टाः प्रशशंसुः प्रजापतिम् अहो एतज्जगत्स्रष्टः सुकृतं भदते कृतं प्रतिष्ठिताः क्रिया यस्मिन् साकमन्नमदामहे तपसा विद्यया युक्तो योगेन सुसमाधिना ऋषीन् ऋषिर्षिकेशः ससर्जाभिमताः प्रजाः तेभ्यश्चैकैकशः स्वस्य देहस्यांशमदादजः यत्तत्समाधियोगर्धी तपोविद्या विरक्तिमत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे 20ोऽध्यायः। हरे नमः हरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द। श्रीकृष्णार्पणमस्तु। हरिः ओं। श्रीगुरुभ्यो नमः। हरिः ओं।